ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां तत्र सम्बोधनत्वस्य स्वरूपं दृष्ट्वा तत्र काले तस्य प्रथमायाः कः अर्थः भवति स्थलविशेषे कदाचित् सम्बोध्य अभिमुखत्वं कदाचित् अभिमुखत्वं कर्तृत्वम् एतदुभयम् इत्यादि दृष्ट्वा तत्र केन केन सम्बन्धेन अन्वयः इत्यपि विशेषतः अंशः दृष्टः आसीत्। इदानीं परमते अनुपपत्तिः प्रदर्श्यते। नैयायिकमते अनुपपत्तिप्रदर्शनं। चैत्र मैत्रः ग्रामं गच्छति इत्यादौ प्रथमान्ते चैत्रे तार्किकमतेऽपि भावनाविशेष्यत्वं नास्ति। चैत्रस्य प्रथमार्थरूप अन्यविशेषणत्वात्। वस्तुतः तत्र इदानीं यत् स्थलद्वयं प्रतिपादितं चैत्रगामानय चैत्रमैत्रः ग्रामं गच्छति इत्येव स्थलद्वयं। तत्र पूर्वं मीमांसकैः एव निरूपितमासीत् चैत्रगामानय इत्यस्मिन् स्थले चैत्रस्यैव कर्तृत्वम् अतः सम्बोध्यत्वं कर्तृत्वम् अभिमुखत्वं कर्तृत्वम् इत्येतदुभयं प्रथमायाः अर्थः इति। चैत्रमैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले सम्बोध्यत्वमात्रं सम्बोधनप्रथमायाः अर्थः। अनन्तरम् अन्यत् एतद् कर्तृत्वं तु मैत्रस्यैव इत्येवमस्ति स्थितिः वस्तुतः। परन्तु तत्र नैयायिकानां मते शमः भवति चैत्रगामानय इत्यस्मिन् स्थले आख्यातोपात्तकृतिः चैत्रे अन्वेति इति वक्तव्यं भवति। यतोहि प्रथमान्तार्थस्य मुख्यविशेष्यत्वं वक्तव्यं। तदर्थं च इदानीं चैत्रस्य मुख्यविशेष्यत्वं वक्तव्यं भवति चैत्रगामानय। तर्हि सम्बोध्यत्वं यद्वर्तते प्रथमाविभक्तेरर्थः सम्बोध्यत्वं। तादृशसम्बोध्यत्वं तत्र विशेष्यम् इति स्वीकर्तुं न शक्यते। प्रातिपदिकार्थं प्रति विशेष्यम् इति स्वीकर्तुं न शक्यते। किमर्थं तत्र यतोहि विशेष्यम् इत्येतत् स्वीक्रियते चैत्रगामानि इत्यस्मिन् स्थले सम्बोध्यत्वम् इति यदि विशेष्यं भवति तर्हि चैत्रस्य इतरविशेषणतया नाम अन्यद्रूपविशेषणतया किं स्यात् तस्य मुख्यविशेष्यत्वं न स्यात्। अस्तु तर्हि प्रकारत्वं स्वीक्रियते नाम प्रातिपदिकार्थे सम्बोध्यत्वं प्रकारविधैव स्वीक्रियते इत्यदि उच्यते तर्हि अनुपपत्तिः अस्ति। कथमनुपपत्तिः? चैत्रमैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले यद्यपि पूर्वस्मिन् स्थले दोषः वार्यते किमर्थं तत्र इतर अविशेषणत्वमेव आयाति। चैत्रगामानि इत्यस्मिन् स्थले सम्बोध्यत्वम् इति प्रातिपदिकार्थे अन्वेति तर्हि तत्र प्रातिपदिकार्थः इतर अविशेषणीभूतो भवति इति कृत्वा आख्यातोपात्तायाः कृतेः चैत्रे सम्बोध्यत्वविशिष्टे चैत्रे कृतेः अन्वयः युज्यते यद्यपि तथापि चैत्रमैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले पुनः शमः। यतोहि मैत्रस्यापि अन्य इतर अविशेषणत्वं वर्तते। पूर्वोक्तया रीत्या प्रथमायाः यः अर्थः सम्बोध्यत्वं तद् चैत्रस्य उपरि प्रकारविधिना भासते इति चैत्रगामानि इत्यादौ स्वीकृतं चेत् अत्रापि तथा स्वीकर्तव्यं। तथा सति तत्र चैत्रे पुनः अन्वयः स्यात्। चैत्रेपि आख्यातोपात्तकृतेरन्वयः स्यात् यतोहि इतर अविशेषणत्वं वर्तते इति कृत्वा तत्र इत्येवं शमः नाम अत्र चैत्रमैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले यदि वार्यते इत्यत्र वारणार्थं किं वक्तव्यं सम्बोध्यत्वे प्रथम प्रातिपदिकार्थः सम्बोध्यत्वे अन्वेति नाम प्रातिपदिकार्थः प्रथमार्थे अन्वेति इति
अत्र मैत्रः ग्रामं गच्छति इत्यत्र अनायत्य स्वीकार्यं। चैत्रगामानय इत्यस्मिन् स्थले तु सम्बोध्यत्वमेव प्रातिपदिकार्थेन्वेति इति एवं वैलक्षण्यं वर्तते तेषां मते। इदं सर्वं मनसि निधाय इदानीं दूषणमभिधीयते। चैत्र मैत्रः ग्रामं गच्छति इत्यादौ प्रथमान्ते चैत्रे तार्किकमतेऽपि भावनाविशेष्यत्वं नास्ति। चैत्रस्य प्रथमा अर्थरूप अन्य विशेषणत्वात्। अत्र यद्यपि चैत्र इति प्रथमान्तमस्ति तथापि तत्र भावना विशेष्यत्वं नास्ति, नाम आख्यातोपात्ता भावना तत्र नान्वेति। आख्यातोपात्ता कृतिः तत्र विशेषणविधया नान्वेति। किमर्थम्? अन्य अविशेषणीभूते इतर अविशेषणत्वम् अपेक्षते। परन्तु इदानीं तादृशचैत्रस्य प्रथमार्थरूप अन्य विशेषणत्वमेव वर्तते। यदि तैः एवं वक्तव्यं मया यत् पूर्वमुक्तं चैत्रगामानय इत्यत्र अन्यथा वक्तव्यं, मैत्रः ग्रामं गच्छति इत्यत्र तैः अन्यथा वक्तव्यमस्ति। अतः अत्र प्रथमार्थरूप अन्यविशेषणत्वं स्वीकृत्य तत्र चैत्रे प्रथमान्तत्वेपि तत्र भावना तत्र नान्वेति इति वक्तव्यम् इति। प्रथमार्थरूप अन्यविशेषणत्वमेव अस्ति इति कृत्वा वस्तुतः इदं दूषणं न भवति इति भाति। नाम पङ्क्तिपठनकाले इदं दूषणं न भवति इति भाति, परन्तु आशयः अन्यादृशः अस्ति ग्रन्थकर्तुः। तार्किक भावनाविशेष्यत्वं नास्ति, प्रथमार्थरूप विशेषणत्वं यस्मात् प्रथमार्थरूप अन्यविशेषणत्वमस्ति तस्मात् चैत्रस्य भावनाविशेषत्वं नास्ति। इष्टापत्तिः मैत्रस्यैव भावनां प्रति विशेषत्वं, चैत्रस्य नास्ति चेत् मास्तु, का हानिः इत्येवं नैयायिकैः इष्टापत्तिः वक्तुं शक्यते। तर्हि इदं कथं दूषणं भवितुमर्हति? इदं दूषणमेव भवितुं नार्हति किल इत्येवं प्रश्नः स्यात्। परन्तु तत्र एवम् अभिप्रायः अस्ति, चैत्रगामानय इत्यस्मिन् स्थले इत्यस्मात् स्थलात् वैलक्षण्यमस्ति। तत्र तु विशेष्यत्वं स्वीक्रियते, अत्र न स्वीक्रियते इति वैलक्षण्यं भवतां पक्षे अस्ति इति द्योतनार्थम् इदमस्ति। अत्र यदि इष्टापत्तिः इत्युच्यते तर्हि चैत्रगामानि इत्यत्र तर्हि मुख्यविशेष्यः कः इत्येवम् आपत्तिर्भवति इति। इदं सर्वं मनसि निधाय दूषणमुच्यमानमस्ति इति। अतः प्रथमार्थरूप अन्यविशेषणत्वमेव चैत्रस्य वर्तते इति कृत्वा तत्र भावनायाः आख्यातोपात्तायाः भावनायाः चैत्रे अन्वयो नास्ति इत्येवम् उक्तम्। यः हेतुरुक्तः तत्र इदानीम् ईषदस्वारस्यमस्ति इति कृत्वा हेत्वन्तरमुच्यते। किमस्वारस्यं? चैत्रः एव पचति इत्यस्मिन् स्थले तत्र एवमपि दृष्टं, चैत्र भिन्नः न पचति। चैत्र पाकानुकूलकृतिमान् यः चैत्रः तद्भिन्नः इति प्रथमान्तार्थस्य चैत्रस्य एवकारार्थ एकदेश अन्यस्मिन् प्रतियोगितया अन्वयः वर्तते। तर्हि प्रथमान्तार्थश्चैत्रः भेदे प्रतियोगितया भासते इति कृत्वा अन्यस्मिन् तत्र तदेव अन्यस्मिन् इति न, भेदे प्रतियोगितया भासते इति कृत्वा इतरविशेषणत्वमेव वर्तते। तत्र प्रकृतस्थले यथा प्रथमार्थरूप अन्यविशेषणत्वम्, अन्यत्र तावत् चैत्रः एव पचति इत्यत्र तादृश निपातार्थ एव कारणं भेदरूप अर्थविशेषणत्वं चैत्रस्य अस्ति चेदपि तत्र आख्यातोपात्त भावनायाः अन्वयः दृष्टः अस्ति। यतोहि पाकानुकूलकृतिमान् चैत्र भिन्न पाकानुकूलकृत्यभाववान् इत्येवं दृष्टम्। तर्हि अत्र कृतेः चैत्रे अन्वयः, चैत्रस्तु मुख्यविशेष्यभूतः
न भवति, यतोहि मुख्यविशेषभूतो नाम तत्र इतरविशेषणत्वमपि वर्तते, भेदे तस्य विशेषणत्वमस्ति। अतः प्रथमार्थरूप अन्यविशेषणत्वम् इति हेतुः एकान्ततः तत्र भावनायाः अन्वये एतन्न भवति किल, यतोहि अन्यविशेषणत्वमस्ति चेदपि तत्र भावनाविशेषत्वम् अन्यत्र दृष्टम्। अतः अन्यविशेषणत्वमस्ति इति कृत्वा भावनाविशेषत्वं नास्ति इति कथं साधयितुं शक्यते इति चेत् द्वितीयः हेतुरुक्तः तत्र आख्यातोपात्तसङ्ख्यान्वयाभावाच्च। सामान्यतः किं भवति, यत्र आख्यातोपात्तसङ्ख्यान्वयः तत्र भावनान्वयः इति तेषां व्याप्तिः। इयमपि व्याप्तिः पूर्वं खण्डिता चेदपि सामान्यतः तत्र यत्र सामान्यतः हेतुद्वयमुच्यते, अवतरणिकायां किञ्चित् भेदं वक्तव्यमिति कृत्वा एवं निरूपणं क्रियते, अन्यत् किमपि न। तत्र आख्यातोपात्तसङ्ख्यान्वयः अत्र नास्ति। तत्र कथमासीत्, चैत्रः एव पचति इत्यस्मिन् स्थले पचतीति एकत्वं चैत्रे अन्वयते। चैत्रः एव पचति, आख्यातोपात्ता संख्या चैत्रे दृश्यते इति कृत्वा आख्यातोपात्ता कृतिः अपि चैत्रे एव अन्वयते। तस्य मुख्ये नाम इतरविशेषणत्वं भवतु मा वा भवतु तन्न विवक्षितं, परन्तु आख्यातोपात्तसङ्ख्यान्वयः यत्र तत्र भावनान्वयः इति सामान्यतः या व्युत्पत्तिरस्ति तदनुसारेण चैत्रः एव पचति इत्यस्मिन् स्थले अन्यविशेषणीभूतेऽप्यर्थे आख्यातोपात्तभावनायाः अन्वयः यथा दृश्यते दृष्टमस्ति, तद्वदत्रापि अन्यविशेषणत्वं भवतु मा वा भवतु, सः हेतुत्वेन न स्वीक्रियते। आख्यातोपात्तसङ्ख्यान्वयः तत्र नास्ति। को नास्ति इति चेत् चैत्रे नास्ति इति कृत्वा तत्र कृत्यन्वयोऽपि न भवति। तर्हि आख्यातोपात्तसङ्ख्यान्वयः मैत्रे वर्तते इति कृत्वा मैत्रे एव कृतेः अन्वयो भवति, चैत्रे न भवति इत्येवम्। अतः तैः सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिरेव भावनान्वयप्रयोजिक इति वाच्यम्। अतः तैः किं वक्तव्यम्, अन्य अविशेषणत्वम् इत्यादि तत्र किं न भवति, हेतुर्न भवति इति कृत्वा तैः एवं परिष्कारः कर्तव्यः नैयायिकैः। प्रथमान्तत्वेपि भावनाविशेष्यत्वं नास्ति, अविशेषणत्वम् इति तु प्रयोजककुक्षौ न प्रविशति। यतोहि चैत्रः एव पचति इत्यादौ श्रमः अस्ति, इतरविशेषणत्वमपि वर्तते। अतः इतरविशेषणत्वादिकञ्च तत्र प्रयोजककुक्षौ न प्रवेशनीयम्। अतः एवं वक्तव्यं, सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिः भावनान्वयप्रयोजिक इति। केवलप्रथमान्तोपस्थितिरिति न, सम्बुद्धिभिन्न प्रथमान्तपदजन्य उपस्थितिः एव। तत्रापि पुनः सङ्ख्यान्वयः इत्यादिकमपि भवतु। अन्यथा चैत्रः इव मैत्रः गच्छति इत्यस्मिन् स्थले पुनः विषमः स्यात्। अतः सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिः एव भावनान्वयप्रयोजिका। चैत्रः एव पचति इत्यस्मिन् स्थलेपि सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिरस्ति चैत्रस्य। एवञ्च तत्र आख्यातोपात्तसङ्ख्यान्वयोऽपि वर्तते। अनन्तरं चैत्रः इव मैत्रः गच्छति इत्यस्मिन्नपि स्थले सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिः वर्तते। इदम् उभयोः, चैत्रमैत्रयोः उभयोः वर्तते चेदपि आख्यातोपात्तसङ्ख्यान्वयस्तु चैत्रः इव मैत्रः इत्यत्र मैत्रे एव वर्तते। मैत्रः गच्छति इत्यत्र मैत्रे वर्तते इति कृत्वा आख्यातोपात्तकृतेः मैत्रे एव अन्वयः इत्येवं निर्णयः कर्तुं शक्यते। इदं तु न ग्राह्यम्, अन्य अविशेषणत्वम् इत्यादि तु न ग्राह्यम्। यतोहि तत्र अन्यविशेषणत्वेपि कृतेरन्वयः दृश्यते। चैत्रः एव पचति इत्यादौ दृश्यते। अतः तत्तु भावनान्वयप्रयोजकं न भवति इत्येवम् अभिप्रायः। अतः एवं भवता परिष्कारः वक्तव्यः, सम्बुद्धिभिन्नप्रथमान्तपदजन्योपस्थितिरेव भावनान्वयप्रयोजिक इति एवं वक्तव्यम्।
तदपि युज्यते वा इति चेत् न युज्यते, न च तदपि वक्तुं शक्यम्। चैत्र गामाने इत्यादौ तदनापत्तेः। तत्र सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिः आख्यातोपात्तसङ्ख्या अन्वय सहकृत आख्यातोपात्तसङ्ख्यान्वय अनुयोगि अनुयोगिनः आख्यातोपाद्यसङ्ख्यान्वय अनुयोगिनः सम्बुद्धिभिन्नप्रथमान्तपदजन्य उपस्थितिः इत्येवं रूपेण यदि वर्तते। तथा सति तत्र भावनायाः अन्वयो भवति इत्येवं वक्तव्यं भवति इति। एवमपि वक्तुं न शक्यते। एवमपि तत्र चैत्रगामानि इत्यादौ तदनापत्तेः। चैत्रगामानि इत्यस्मिन् स्थले तत्र सम्बुद्धिभिन्नप्रथम अन्तपदजन्योपस्थितिः इति वक्तुं न शक्यते, यतोहि सम्बुद्धिरेव वर्तते। तत्र आख्यातोपात्तसङ्ख्यान्वयः वर्तते चैत्रे, यद्यपि चैत्राः हे चैत्राः आनयत इत्येवं किञ्चिदुच्यते चेत्, हे चैत्राः गाम् आनयत इत्युक्तं चेत् तत्र सङ्ख्यायाः अन्वयः स्पष्टतया चैत्रे प्रतीयते। चैत्र गामानय, चैत्राः गामानयत इत्येवं रूपेण निरूपणकाले आख्यातोपात्तसङ्ख्यान्वयस्तु चैत्रे वर्तते, सम्बुद्धिभिन्नप्रथमान्तपदजन्योपस्थितिर्नास्ति इति कृत्वा अत्र भावनायाः अन्वयः चैत्रे न स्यादित्येवम् आपत्तिरस्ति इति। अतः भवद्भिः प्रथमान्तपदजन्योपस्थितिः इति वक्तुं न शक्यते। यद्यपि चैत्रः मैत्र चैत्र मैत्रः ग्रामं गच्छति इत्यादौ तथा भवति चेदपि चैत्रगामानि इत्यादौ शमः अस्ति इति। अतः तदपि भवता निवेशयितुं न शक्यते। न च तत्र त्वं पदाध्याहारः तथा त्वे भो ब्राह्मणाः त्वं पच इति प्रयोगः बत्तिः। त्वं पदमध्याहृत्य तत्र पदप्रयोगः कर्तुं शक्यते इत्येवं प्रश्नः। तत्र किम् नाम कथं तर्हि वारणं भवति इति चेत् अयमेव नियमः। कः नियमः? सम्बुद्धिभिन्नप्रथमान्तपदजन्योपस्थितिरेव प्रयोजिका, भावनान्वयप्रयोजिका इत्येव नियमः भवतु। तथापि चैत्रगामानि इत्यस्मिन् स्थले चैत्रस्य सम्बोधनप्रथमान्त अर्थस्य विशेष्यत्वं न स्वीक्रियते, अपि तु अन्यस्यैव। कस्य इति चेत् तत्र त्वं शब्दस्य अध्याहारः क्रियते। त्वं शब्दस्य अध्याहारं कृत्वा चैत्र त्वं गामानय इत्येवम् उच्यते। अतः सङ्ख्यान्वयः आख्यातोपात्तसङ्ख्यान्वयोऽपि युष्मच्छब्दार्थे भवति, त्वम् इति अध्याहृतपदस्य अर्थे भवति। एवञ्च तत्र एतदपि प्रथमान्तपदजन्य नाम सम्बुद्धिभिन्न प्रथमान्तपदजन्योपस्थितिरपि वर्तते इति कृत्वा त्वम् इति सम्बुद्धिभिन्नप्रथमान्तं पदं तदर्थस्य भावनां प्रति विशेष्यत्वं वक्तुं शक्यते। अतः अयं सम्बुद्धिभिन्नप्रथमान्तपदजन्योपस्थितिः तादृश आख्यातान् सङ्ख्यान्वय अदि सहकृत तत्र भावनान्वयप्रयोजिका भवति किल इत्येव वक्तव्यं किल इत्येवं सामान्यतः अभिप्रायः। शङ्काजाः। अतः न च तत्र त्वम्पदाध्याहारः इति न च तथा त्वे यदि युष्माभिः चैत्रगामानि इत्यत्र त्वं शब्दस्य अध्याहारं कृत्वा पूर्वोक्त भावनान्वयप्रयोजकस्य समर्थनं क्रियते तर्हि अन्यत्र श्रमः। तथा त्वे भो ब्राह्मणाः त्वं पच इति प्रयोगापत्तिः। यतोहि भो भवद्भिः किम् उक्तं? त्वम् इति शब्दः अध्याह्रियते इत्युक्तम्। अत्र भो ब्राह्मणाः पचत इति वक्तव्यमासीत्, परन्तु त्वं शब्दः अध्याह्रियते चेत् भो ब्राह्मणाः त्वं पच इत्येवं प्रयोगः स्यात्। अत्र दोषः कः इति चेत् सम्बोधनस्थले तु बहुवचनं वर्तते, अनन्तरम् आख्यातस्थले तु एकवचनं वर्तते। एवं न युज्यते। भो ब्राह्मणाः पचत यूयं पचत इति इत्येव वक्तव्यम्। अत्र त्वं शब्दः अध्याहर्तुं न शक्यते, सङ्ख्यास्थले अनुपपत्तिरस्ति।
इति इत्येवं प्रयोगः तत्र स्यात्। तदपि वयं वारयितुं प्रभवामः इत्यग्रे प्रश्नः। न च युष्मदर्थकर्तृसम्बुद्ध्योः एकसङ्ख्याकत्वम् इत्येवं कश्चन अन्यः नियमः। युष्मदर्थकर्ता पञ्च सम्बुद्धिः अनयोः एकसङ्ख्याकत्वम् इत्येवं। नाम यत्र युष्मत् शब्दस्य प्रयोगो भवति तस्य एवञ्च सम्बुद्धिः अनयोः नियमेन एकसङ्ख्याकत्वम् अपेक्षते इति नियमः प्रकल्प्यते। तथा भो ब्राह्मणाः यूयं पचत इत्येवं तत्र युष्मत् शब्दार्थः यः अनन्तरं सम्बुद्धिः एका एव संख्या अपेक्षते। तथा सति त्वं पच इति तु वक्तुं न शक्यते। किमर्थम् इति प्रयोगः वार्यते। कथं वार्यते इति चेत् ब्राह्मणाः इति सम्बोधनस्थले तु बहुत्वं वर्तते। त्वम् इति युष्मत् शब्दार्थस्य एकत्वं वर्तते इति कृत्वा अत्र कर्तृभूतः यः युष्मदर्थः त्वम् इत्यस्य अर्थः अनन्तरं सम्बुद्धेरर्थः उभयोः एकसङ्ख्याकत्वं नास्ति। सम्बुद्ध्यर्थस्थले बहुत्वं युष्मदर्थकर्तृस्थले तु एकत्वम् इति भिन्नसङ्ख्याकत्वं वर्तते। अतः एतादृशनियमं प्रकल्प्य युष्मदर्थकर्तृसम्बुद्ध्योः एकसङ्ख्याकत्वम् इति नियमं प्रकल्प्य अत्र भो ब्राह्मणाः त्वं पच इति प्रयोगः वारयितुं शक्यते इति चेत् व्युत्पत्त्यन्तरकल्पनापत्तेः पुनः युष्मदर्थकर्तृसम्बुद्ध्योः एकसङ्ख्याकत्वम् इत्यादि व्युत्पत्त्यन्तरं किञ्चित् प्रकल्पनीयं भवति इति कृत्वा गौरवम्। अतः भवतामपि अत्र श्रमः भवति। चैत्रगामानि इत्यादिषु स्थलेषु युष्मच्छब्दः अध्याह्रियते सत्यं तर्हि ब्राह्मणाः पचत इत्यत्र त्वं शब्दः तत्र अध्याहर्तव्यः स्यात्। तत्र पुनः यूयम् इत्याद्यध्याहारे युष्मदर्थकर्तृसम्बुद्ध्योः एकसङ्ख्याकत्वमित्यपि नियमः कल्पनीयः। अध्याहारश्च अङ्गीकार्यः इत्यादि बहु गौरवमस्ति। तदपेक्षया चैत्रस्यैव अन्वयः वक्तुं चैत्रे एव भावनान्वयः वक्तुं शक्यते। तथा यदि उच्यते मैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले पुनः श्रमः भवति इत्येवं वस्तुतः ग्रन्थस्य अभिप्रायः अस्ति। एतेन अभिमुखत्वादेः सर्वत्र प्रातिपदिकार्थप्रकारत्वम् इत्यपास्तं चैत्र मैत्रः पचति इत्यादौ चैत्रे भावनाद्यन्वयपत्तेः। एकः पक्षः वर्तते अभिमुखत्वं सम्बोधनप्रथमायाः यः अर्थः अभिमुखत्वं सः तादृश अर्थः सर्वत्र प्रातिपदिकार्थप्रकारीभूयैव भासते इत्येवं। प्रातिपदिकार्थस्य यतोहि तत्र चैत्र गामानि इत्यस्मिन् स्थले चैत्रस्य एव विशेषत्वं वक्तुं शक्यते। अन्यथा तत्र पुनः अध्याहारादि गुरुभूतकल्पना भवति इति कृत्वा चैत्रस्यैव विशेषत्वं वक्तव्यं। तथा सति अभिमुखत्वं यद्वर्तते प्रथमायाः अर्थः यः अभिमुखत्वरूप अर्थः सः तत्र प्रातिपदिकार्थे विशेषणविधयैव भासते इत्येवम्। अतः प्रातिपदिकार्थप्रकारत्वं सर्वत्र अभिमुखत्वादेः इति तेन चैत्रगामानि इत्यत्र अध्याहारस्याप्यपेक्षा नास्ति। अनन्तरं तादृशनियमकल्पनस्य युष्मदर्थकर्तृसम्बुद्ध्योरेकसङ्ख्याकत्वमित्यादि नियमकल्पनस्याप्यपेक्षा नास्ति इति यन्मतं तदपास्तं। किमर्थं चैत्र मैत्रः पचति इत्यादौ चैत्रे भावनाद्यन्वयापत्ते। यदि अभिमुखत्वं सर्वदा प्रातिपदिकार्थे प्रकारीभूय भासते तर्हि अन्य अविशेषणत्वं वर्तते। प्रथमान्तपदजन्योपस्थितिरस्ति। अतः अस्य मुख्यविशेष्यत्वं स्यात्। तत्र भावनादि अन्वयः स्यात्। यद्यपि तत्र आख्यातोपात्तसङ्ख्यान्वयः इति नास्ति। इदं तु न वर्तते आख्यातोपात्तसङ्ख्यान्वयः इति। तावतापि सामान्यतः अपरः यः न्यायः वर्तते अपरः न्यायो नाम अपरं यत् प्रयोजकं भावनान्वये किम् इति चेत् इतर अविशेषणत्वे सति प्रथमान्तपदजन्योपस्थितिः इत्येवं प्रथमान्तोपस्थितत्वमिति तत्तु चैत्रस्यापि वर्तते। यतोहि अभिमुखत्वं सर्वत्र प्रकारत्वविधयैव भासते चेत् चैत्र इत्यत्रापि प्रकारविधना भासते इति वक्तव्यं। तथा सति
अत्र किं भवति उपस्थापितत्वमप्यस्ति इतर अविशेषणत्वमपि वर्तते यतोहि अभिमुखत्वं विशेषणमस्ति न तु चैत्रं प्रति विशेष्यम् अतः तत्रापि संख्या भावनायाः अन्वयः आपद्येत इत्येवं तत्र दूषणम् उक्तमस्ति व्याख्यानम् संख्यातिरिक्तसुबर्थः प्रकृत्यर्थविशेषतया भासते इति नियमे संख्याभेदवत् सम्बोधनभेदोऽपि निवेशनीयः अतः सम्बोधनस्य प्रकृत्यर्थविशेषणतया भानेऽपि न क्षतिः इति नैयायिकाः तदयुक्तम् चैत्र इत्यादौ चैत्रादेः अन्य अविशेषणीभूतप्रथमान्तपदोपस्थाप्यत च तत्र आख्यातार्थकृतेः प्रकारतरान्वयापत्तेः इति आशयेनः चैत्रमैत्रः ग्राममिति संख्यातिरिक्तसुबर्थः प्रकृत्यर्थविशेषतया भासते संख्यातिरिक्त संख्या नाम लिङ्गसङ्ख्यातिरिक्तः यः सुबर्थः सः प्रकृत्यर्थविशेषतया भासते इति यः नियमः ग्रामम् इत्यादौ संख्या भिन्नः अर्थः कर्मत्वरूप अर्थः सुबर्थः सः प्रकृत्यर्थ विशेषतया नाम एतत् ग्रामविशेषतयैव सः भासते इत्येवं तत्र दृष्टं ग्रामं गच्छति इत्यादिषु स्थलेषु परन्तु तादृशनियमे यथा संख्याभेदः प्रवेशितः संख्यातिरिक्तसुबर्थ इत्यत्र संख्याभेदः प्रवेशितः लिङ्गभेदोऽपि तत्र तत्र अन्वेषणीयः यतोहि तत्र रामेण दीयते इत्येवं किञ्चित् वाक्यं स्वीक्रियतां रामेण दीयते रामेण हतः इत्येवं तत्र पुनः रामस्य लिङ्गमपि भासते पुंस्त्वं संख्या एवञ्च कृतिः यतोहि अयम् एतत् कर्तृर्थे तृतीया अस्ति कर्मणि प्रयोगः वर्तते इति कृत्वा कर्तरि तृतीया अस्ति तस्मात् तत्र कृतिर्बुध्यते लिङ्गं संख्या अपि लिङ्गं पुंस्त्वं संख्या एकत्वम् इत्येवं तर्हि संख्यातिरिक्तसुबर्थ इति चेत् लिङ्गं प्रति रामस्य तत्र अन्वयः स्यात् लिङ्गे अन्वयः स्यात् संख्यातिरिक्तसुबर्थः लिङ्गमपि तत् प्रकृत्यर्थविशेषतया नाम पुनः रामं प्रति विशेषतया इत्यादि स्यात् अतः अभिप्रायः कः लिङ्गसङ्ख्याव्यतिरिक्तसुबर्थः इत्येव अभिप्रायः अस्ति इति अतः तत्र यथा लिङ्गसङ्ख्ययोः भेदः प्रवेशितः अस्मिन् नियमे तद्वत् सम्बोधनभेदोऽपि निवेशनीयः सम्बोध्यत्वभेदोऽपि तत्र प्रवेशनीयः तथा सति एवं भवति लिङ्गसङ्ख्यासम्बोधनव्यतिरिक्तः यः सुबर्थः सः प्रकृत्यर्थविशेषतया भासते तर्हि एतेषां लिङ्गसङ्ख्यायोः एतयोः लिङ्गसङ्ख्ययोः सुबर्थत्वेपि प्रकृत्यर्थं प्रति यथा प्रकारत्वं सम्भवति तद् सम्बोधनस्यापि प्रकृत्यर्थे विशेषणत्वम् वक्तुं शक्यते क्षतिर्नास्ति इत्येवं अतः संख्यातिरिक्तसुबर्थः प्रकृत्यर्थविशेषतया भासते इति नियमे संख्याभेदवत् सम्बोधनभेदोऽपि निवेशनीयः अतः सम्बोधनस्य प्रकृत्यर्थविशेषणतया भानेऽपि न क्षतिः इति नैयायिकः तदयुक्तं यथा लिङ्गसङ्ख्ययोः विशेषणतया भानं भेदः प्रवेशितः इति कृत्वा तद्वत् सम्बोधनस्यापि विशेषणतया भान अङ्गीकर्तुं शक्यते इति तदयुक्तं चैत्रः इत्यादौ चैत्रादेरन्य अविशेषणीभूतप्रथमान्तपदोपस्थाप्यत च तत्र आख्यातार्थकृतेः प्रकारतया अन्वयापत्तेः इत्याशयेनः चैत्रमैत्रः ग्रन्थः यदि तथा उच्यते चैत्र गामानि इत्यस्मिन् स्थले शमः न स्यात् परन्तु चैत्र मैत्रः ग्रामं गच्छति इत्यस्मिन् स्थलेपि सम्बोधन अर्थस्य चैत्रं प्रति यदि विशेषणत्वं स्वीक्रियते तर्हि अन्य अविशेषणीभूतप्रथमान्तपदोपस्थितिः चैत्रस्यापि वर्तते इति कृत्वा आख्यातार्थकृतेश्चैत्रेऽप्यन्वयः स्यात् इत्येवम् आपत्तिः इति वक्तुं चैत्रमैत्रः ग्राममित्यादि विषयः आरब्धः इत्येवम् भावनाविशेष्यत्वं तन्निरूपितविशेष्यत्वं भावनानिरूपितविशेष्यत्वम् इति नास्ति इति तच्च परेषाम् इष्टमेव
परन्तु तन्नोपपद्यते। तदुक्तरीत्या चैत्राद्यर्थस्य अन्य अविशेषणतया तत्र आख्यातार्थभावनान्वयस्य दुर्वारत्वात् अतः सम्बोधनस्यैव विशेष्यत्वं स्वीकार्यं तथा तन्मते दोषो वार्यते इत्याह प्रथमार्थरूपेति नास्ति इति भावनाविशेष्यत्वं नास्ति इति वस्तुतः इदम् इष्टमेव चैत्रस्य मैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले चैत्रस्य भावनाविशेषत्वं नास्ति चेत् इष्टमेव परन्तु दूषणमिदं कथमुच्यते तन्नोपपद्यते इति तदुक्तरीत्या चैत्राद्यर्थस्य अन्य अविशेषणतया एवं सङ्ख्यातिरिक्तसुबर्थः प्रकृत्यर्थविशेषतरा भासते इति सङ्ख्याभेदः यथा निवेशतः सम्बोधनभेदोऽपि निवेशनीयः इति अतः सम्बोधनस्य प्रकृत्यर्थविशेषणतया भानेऽपि क्षतिर्नास्ति इति यत् नैयायिकैः सामान्यतः उच्यते तदनुसारेण तदुक्तरीत्या तादृशपूर्वं नैयायिकैरुक्तरीत्या चैत्राद्यर्थस्य अन्य अविशेषणतया तत्र किं स्यात् आख्यातार्थभावनान्वयः भवेत् यद्यपि उपरिष्टात् पश्यामश्चेत् इदं नैयायिकानाम् इष्टमेव कथम् एवं दूष्यते इति भाति परन्तु तैः चैत्रगामानय इत्यस्मिन् स्थले कृत्यन्वयार्थं यादृशः प्रकारः स्वीक्रियते तद्विरुध्यते यादृशी रीतिः आद्रियते तद्विरुद्धा रीतिः अत्र आश्रयणीया भवतीति दोषापादनम् अत्र क्रियमाणमस्ति सम्यक् अत्र व्याख्याने विवृतमस्ति अतः सम्बोधनस्यैव विशेष्यत्वं स्वीकार्यम् तदा तन्मतेऽपि दोषो वार्यते इत्याह प्रथमार्थरूपेति सम्बोधनस्य यदि विशेष्यत्वं स्वीक्रियते तर्हि अन्यविशेषणीभूतः एव प्रथमार्थः जातः इति कृत्वा भावनान्वयः वारयितुं शक्यते अतः सम्बोधनस्यैव विशेष्यत्वं स्वीकार्यम् तदा तन्मते दोषः वार्यते यतोहि प्रथमार्थस्य अन्यविशेषणत्वमेव अस्ति इति कृत्वा इत्यभिप्रायेण उक्तं प्रथमार्थरूप अन्यविशेषणत्वात् प्रथमार्थरूपे सम्बोधने चैत्रादेर्विशेषणतया अन्य अविशेषणत्वाभावादित्यर्थः प्रथम अर्थरूपः सम्बोधनरूप अर्थः तत्र चैत्रादेर्विशेषणत्वमेव अस्ति इति कृत्वा अन्य अविशेषणत्वं नास्ति इति ननु तिङर्थसङ्ख्यान्वयेव तदर्थभावनान्वयः इति नियमेन प्रकृते चैत्रे तिङर्थसङ्ख्यायाः अनन्वयात् भावनायाः अप्यन्वयो न भवति इत्यतः तत्र आख्यातेति द्वितीयः हेतुः किमर्थम् इति चेत् तत्र उच्यते तिङर्थसङ्ख्या अन्वयिनी भावनायाः अन्वयः इत्येवं नियमः तिङर्थसङ्ख्यायाः यत्र अन्वयः भवति तत्र भावनायाः अन्वयः इति नियमः तादृशनियममनुसृत्य यदि विचारः क्रियते तर्हि चैत्रे तिङर्थसङ्ख्यान्वयः नास्ति इति कृत्वैव भावनान्वयः वारयितुं शक्यते इति अतः चैत्रतिङर्थसङ्ख्यायाः अनन्वयात् भावनायाः अप्यन्वयो न भवति इत्यभिप्रायेण द्वितीयः हेतुः तत्र आख्याते इति अन्वयाभावात् चेत् अस्य न दोषः इत्यप्ययुक्तम् इति शेषः अन्वयाभावाच्च न दोषः एवम् अध्याहारः कर्तव्यः
इत्यप्ययुक्तमिति न दोषः इत्यप्ययुक्तम् नाम तार्किकमतेऽपि भावनाविशेषत्वं नास्ति तत्र आख्यातोपात्तसङ्ख्यान्वयाभावाच्च सङ्ख्यान्वयभावाच्च न दोषः इत्यपि न युक्त इत्यप्ययुक्तमिति शेषः आख्यातार्थसङ्ख्यायाः नामार्थे अन्वयाभावस्य पूर्वमुक्तत्वादिति भावः अयमपि दोषः आख्यातार्थसङ्ख्यायाः नामार्थे अन्वयः वक्तुं न शक्यते विप्रकृष्टत्वात् तर्हि तत् लक्षितकृतमेव नाम नाम आख्यातलक्षितकर्तर्येव अन्वयते इत्याद्यंशाः पूर्णं निरूपिताः अतः अयमपि पक्षः न समीचीनः इत्येवम् अभिप्रायः द्योतनीयः इति व्याख्याकारैः उक्तम् अतः नैयायिकैः एवं वक्तव्यम् इत्यग्रे कोटिरस्ति अतः प्रथमार्थस्य सम्बोधनस्य प्रकृत्यर्थविशेषणत्वायोगात् सम्बोधनस्य प्रकृत्यर्थविशेषणत्वं स्वीक्रियते मैत्रः ग्रामं गच्छति इत्यत्र श्रमः अस्ति अतः विशेषणत्वं वक्तुं न शक्यते तस्मात् सम्बुद्धिभिन्नमिति वक्तव्यं नैयायिकरीत्या चैत्रादेः अन्य अविशेषणीभूतप्रथमान्तपदोपस्थाप्यतया तत्र आख्यातार्थान्वयवारणाय सम्बुद्धिभिन्नेति विशेषणदाने गौरवम् इति तात्पर्यम् नैयायिकरीत्या चैत्रादेः अन्य अविशेषणीभूत प्रथमान्तपदोपस्थाप्यतया तत्र आख्यातार्थान्वयः वारणीयः यत्र सङ्ख्यान्वयः इत्याद्युच्यते चेत् तदपि क्वचित् अयमंशः वारितः एव अस्ति सङ्ख्यान्वयः तत्र भावनायां प्रथमार्थार्थे आख्यातोपात्तसङ्ख्यान्वयः न भवति इति उक्तमेव अस्ति अतः अन्यत् किञ्चित् वक्तव्यं तत् सम्बुद्धिभिन्नमित्यादि यदि दीयते आख्यातार्थान्वयवारणाय एवं दीयते तर्हि सम्बुद्धिभिन्नेति विशेषणदाने गौरवं भवति तद्भेदः प्रवेशनीयः इति कृत्वा इति वस्तुतः तात्पर्यं वाच्यं नाम वक्तव्यं तथापि दोषो दुर्वारः इत्याह न चेति न हि इत्यर्थः न च तदपि वक्तुं शक्यं न हि तदपि वक्तुं शक्यम् इत्येव तदनापत्तेः इति चैत्रगामानि इत्यादौ तदनापत्तेः इत्यस्ति तदनापत्तेः आख्यातार्थस्य चैत्रे अन्वय अनापत्तेः यतोहि सम्बुद्धिभिन्न प्रथमार्थः अपेक्षते चेत् प्रथमायाः अर्थः तत्र चैत्र इति न भवति अतः प्रथमार्थ इति न प्रथमान्त प्रातिपदिकार्थः इति चेत् चैत्र इति न भवति एतद्दोषपरिहारं शङ्कते न चेति पुनः न च तत्र त्वं पदाध्याहारः इत्येवं तथात्वे आख्यातार्थान्वयवारणाय युष्मच्छब्द अध्याहारे त्वं शब्दाध्याहारः यदि क्रियते तथात्वे नाम तादृश त्वं शब्दाध्याहारः यदि क्रियते चेत् इत्येवं प्रयोगापत्तिः भो ब्राह्मणाः त्वं पच इति प्रयोगापत्तिः सम्बोधनान्त आख्यातार्थयोः सामानाधिकरण्याभावात् तदापत्तिः इति भावः सम्बोधनन्तस्य तत्र आख्यातार्थसङ्ख्यायाः आख्यात उपात्तसङ्ख्यायाः अन्वयः तत्र प्रथमान्तार्थे न भवति अपि तु अध्याहृत युष्मच्छब्दार्थे एव भवति तर्हि भो ब्राह्मणाः त्वं पच इत्यपि प्रयोगः स्यात् इत्येव यतोहि तत्र इदं नास्ति सामानाधिकरणं नास्ति पदान्तरान् अध्याह्रियते चेत् अध्याहृतपदस्यैव सामानाधिकरण्यं भवति आख्यातसामानाधिकरण्यं भवति सम्बोधनस्य तथा नास्ति इति कृत्वा भिन्नसङ्ख्याकत्वं स्यादिति एतद्दोषपरिहारमपि शङ्कते न चेति युष्मदर्थकर्तृसम्बुद्ध्योः एकसङ्ख्याकत्वम् इति परिहारः तदपि न एकसङ्ख्याकत्वमिति अत्र शब्दशक्तिरेव बीजम् इदं कथं कल्प्यते शब्दसार यथा तत्र अनुभवारूढमस्ति तस्मात् कल्प्यते इति एतेन इति पक्षान्तरं मध्ये आरब्धम् एतेन अभिमुखत्वादेः इति इत्यस्य अर्थं विषयति चैत्रः मैत्रः पचति इति चैत्रः इति न चैत्र मैत्रः पचति इत्यादौ चैत्रे
एतेन केन इत्येवं प्रश्नः भवति तदर्थम् उच्यते एतेन अपास्तं तर्हि हेतुः वक्तव्यः अतः तदर्थः अत्र विव्रियते चैत्र मैत्रः पचति इत्यादौ चैत्रे भावनाद्यन्वयः तत्र स्यात् इत्येवम् इत्येतादृशरूप दोषसद्भाव प्रातिपदिकार्थप्रकारत्वमेव सर्वत्र अभिमुखत्वादेः इत्यादि पक्षः न उचितः इत्येवम् अभिप्रायः वर्तते अनन्तरं मीमांसकमते उक्तदोषवारणरीतिः आहत्य एतावता किं प्रतिपादितमिति चेत् अन्यस् तत्र चैत्र गामानय इत्यस्मिन् स्थले आख्यातोपात्तकृतेः चैत्रे अन्वयः वक्तव्यः अनन्तरं कृति लिङ्गकृत्योः न लिङ्गमिति न क्षन्तव्यः सङ्ख्याकृत्योः चैत्रे अन्वयः वक्तव्यः चैत्र मैत्रः ग्रामं गच्छति इत्यत्र मैत्रे अन्वयः वक्तव्यः क्वचित् अन्यविशेषणत्वमस्ति चैत्र मैत्रः ग्रामं गच्छति इत्यत्र चैत्रस्य अन्यविशेषणत्वम् अङ्गीकर्तव्यम् अनन्तरं चैत्र गामानि इत्यत्र अन्यविशेषणत्वं नास्ति इति वक्तव्यम् अन्यथा अध्याहारः कर्तव्यः अध्याहारः क्रियते चेत् पुनः युक्त्यन्तरं नियमान्तरं व्युत्पत्त्यन्तरं कल्पनीयं भवति इत्यादि गौरवमस्ति इत्येव निरूपितम् अयं दोषः मीमांसकमतेपि वर्तते तर्हि कथं दोषः वर्तते इति चेत् पूर्वं निरूपितं चैत्रगामानय इत्यस्मिन् स्थले अभिमुखत्वं कर्तृत्वम् इत्येतदुभयं प्रथमार्थः चैत्र मैत्रः ग्रामं गच्छति इत्यस्मिन् स्थले अभिमुखत्वमेव प्रथमार्थः न तु कर्तृत्वम् इत्येवम् इदं भवता कथं वार्यते एकत्र सम्बोधनस्थले कर्तृत्वमर्थः स्वीकृतः एकत्र न स्वीकृतः यथा नैयायिकमते दोषः आसीत् एकत्र सम्बोध्यत्वस्य प्रकारत्वम् अपरत्र सम्बोध्यत्वस्य विशेषत्वं तद्वत् एतैः एकत्र कर्तृत्वं प्रथमार्थः एकत्र कर्तृत्वं न केवलम् अभिमुखत्वमेव इत्येव इति वैलक्षण्यं भवता कथं सम्पाद्यते अन्यत्र नैयायिकेन तत्र कथं समीचीनतया किञ्चिदुक्तं तत्र व्युत्पत्त्यन्तरकल्पनमित्याद्युक्तं तर्हि सः दोषः भवतामप्यस्ति अत्र इत्येवं श्रमः भवति अतः परोक्तः परपक्षे यथा दूषणमुक्तं स्वपक्षेपि क्व कर्तृत्वं लक्षणीयं क्व कर्तृत्वं न लक्षणीयम् इत्यत्र पुनः व्युत्पत्त्यन्तरं कल्पनीयं स्यादेव अतः वस्तुतस्तु इति पक्षः आरब्धः वस्तुतस्तु अस्मन्मतेपि चैत्र मैत्रः पचति इत्यादौ चैत्रस्य कर्तृत्वेन भावनान्वयस्य निवारयितुमशक्यत्वात् यतोहि तत्र यावत्पर्यन्तं व्युत्पत्त्यन्तरं नोच्यते तावत्पर्यन्तं तत्र चैत्रगामानि इत्यत्र यदि कर्तृत्वमस्ति अत्रापि कर्तृत्वं स्यादेव क्वचित् कर्तृत्वम् अङ्गीक्रियते क्वचित् कर्तृत्वं नार्थ इत्युच्यते तर्हि तत्र नियमो न भवति एकत्र कर्तृत्वमर्थ इत्युक्तं चेत् सर्वत्र कर्तृत्वमर्थ इति वक्तव्यमेव शब्दः अस्ति चेत् अर्थम् उपस्थापयत्येव इत्येवम् अतः अत्र वारणं कर्तुं न शक्यते कर्तव्यं चेत् व्युत्पत्त्यन्तरं वक्तव्यं व्युत्पत्त्यन्तरमुच्यते चेत् गौरवम् अतः इति सर्वम् अभिप्रायः व्युत्पत्त्यन्तरं वक्तुं शक्यते कथमिति चेत् तत्र आख्यातसमानाधिकरणसम्बोधनस्थले समानाधिकरणसम्बोधनप्रथम इति वर्तते तत्र कर्तृत्वम् अर्थः आख्यातसमानाधिकरणसम्बोधनम् इति नास्ति तर्हि तत्र अभिमुखत्वमात्रमर्थः इत्येवं समर्थयितुं शक्यते परन्तु तत्र लक्षणा वा शक्तिर्वा इत्यादि पुनः विशेषतः श्रमः भवति अतः तदर्थं च एतैः लघु उपायः प्रदर्श्यते तादृशव्युत्पत्त्यादि कल्पनीयं व्युत्पत्त्यन्तरं कल्पनीयं पुनः कर्तृत्वे लक्षणा वा शक्तिर्वा इत्यादिकं च किञ्चित् वक्तव्यम् तत्र
व्युत्पत्त्यन्तरकल्पनेऽपि श्रमः अस्ति। आख्यात सामानाधिकरण्यस्थले कर्तृत्वं भवति इति मया उक्तं। सामान्यतः व्युत्पत्तिः एवं भवति। आख्यातसामानाधिकरण्यमस्ति चेत् सम्बोधनस्य कर्तृत्वं तत्र अर्थः स्वीक्रियते। आख्यातसामानाधिकरण्यमिति नास्ति, कर्तृत्वं न भवति इति यदि उच्यते, तर्हि हे चैत्र ओदनः पक्तव्यः इति कर्मणि प्रयोगः क्रियते। तत्र आख्यातसामानाधिकरण्यं न वर्तते, ओदनस्यैव आख्यातसामानाधिकरण्यं वर्तते। तर्हि आख्यातसामानाधिकरण्यं नास्ति इति कृत्वा तत्र कर्तृत्वलक्षणम् अपि तत्र न स्यात्, कर्तृत्वबोधः न स्यात्। किमुक्तम् आख्यातसामानाधिकरण्यमिति नास्ति, कर्तृत्वबोधो न भवति। तर्हि चैत्रगामानय इत्यस्मिन् स्थले चैत्र पच इत्यादिषु स्थलेषु तत्र आख्यातसामानाधिकरण्यं वर्तते इति कृत्वा कर्तृत्वमर्थः स्वीक्रियते। चैत्र मैत्रः गामानयति, मैत्रः पचति इत्यादि वाक्यं स्वीक्रियते, तर्हि आख्यातसामानाधिकरण्यं नास्ति, अतः कर्तृत्वमर्थः न स्वीक्रियते। इत्येवं व्युत्पत्तिः कल्प्यते चेदपि सापि व्युत्पत्तिः क्वचित् भग्ना भवति कर्मणि प्रयोगे। कर्मणि प्रयोगे एवं तत्र चैत्र ओदनः पक्तव्यः, चैत्र गौः आनेतव्या इत्येवं यदि उच्यते, आख्यातसामानाधिकरण्यं नास्ति पुनः। आख्यातसामानाधिकरण्यं गौः ओदनः इत्यनयोः एव वर्तते, चैत्रस्य नास्ति इति कृत्वा तत्र कर्तृत्वबोधो न स्यात्। अतः एवं रीत्यापि तत्र मीमांसकेन नियमः कल्पयितुं न शक्यते। मीमांसकमतेऽपि दोषः वर्तते, क्व कर्तृत्वं बुध्यते क्व न बुध्यते इत्यत्र नियम अनुपपत्तिरूपदोषः अस्ति इति। अतः अस्मन्मतेऽपि चैत्र मैत्रः पचति इत्यादौ चैत्रस्य कर्तृत्वेन भावनान्वयस्य निवारयितुम् अशक्यत्वात्। यतोहि कर्तृत्वम् इदं किम् अभिप्रेत्य कर्तृत्वमर्थ उच्यते चेत् सर्वत्र कर्तृत्वमर्थः स्यात्। तर्हि चैत्र मैत्रः पचति इत्यत्रापि कर्तृत्वमर्थः स्यात्। उक्तनियमः यदि स्वीक्रियते तर्हि अन्यत्र नियमः कल्पयितुमेव न शक्यते इति निरूपितं मया। अतः भावनान्वयस्य निवारयितुम् अशक्यत्वात्, सर्वत्र नियमान्तरस्य च कल्पयितुम् अशक्यत्वात् अत्र आख्यातसामानाधिकरण्यं नास्ति, तस्मात् कर्तृत्वेन भावनान्वयः वार्यते चेदपि तदनं पुनः आख्यातसामानाधिकरण्यं चैत्र ओदनः पक्तव्यः इत्यत्रापि नास्ति, तत्रापि कर्तृभावनान्वयः न स्यात्। एवम् आपत्तिः। अतः यस्मिन् स्थले सङ्ग्रहार्थं यदि व्युत्पत्त्यन्तरं कल्प्यते, अन्यस्मिन् स्थले पुनः अव्याप्तिः स्यात् इत्येवम् आपत्तिः भवति। अतः इदं सर्वं त्यक्त्वा युक्त्यन्तरम् अन्वेषणीयं भवति। अतः सर्वत्र सम्बोधनमेव सम्बुद्धिप्रथमायाः अर्थः भवतु, न तु कर्तृत्वमपि। अभिमुखत्वमेव भवतु, कर्तृत्वं मास्तु। तर्हि चैत्र पच इत्यादिषु कथं पूर्वं चैत्र गामानि इत्यादिषु कर्तृत्वबोधः अपेक्षते किल, तत्र उच्यते इत्यादौ मध्यमपुरुषस्थले तत्र नियमेन मध्यमपुरुषं भवति, तादृशस्थले मध्यमपुरुषप्रयोगो भवति। मध्यमपुरुषस्थले आख्यातेन सम्बोध्यायास्तद्व्यक्तेः एव पाठभेदः, सम्बोध्यतावत् व्यक्तेः एव, सम्बोध्यतावती या व्यक्तिः, सम्बोध्यतावत् व्यक्तेरेव कर्तृत्वेन लक्षणात् न सम्बोध्यातिरिक्तस्य कर्तृत्वप्रसङ्गः इति ध्येयम्। मध्यमपुरुषस्थले श्रमः अस्ति, चैत्र पच, चैत्र गामानय इत्येवं मध्यमपुरुषस्थले श्रमः अस्ति। तत्र युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इत्येवं अत्र मध्यमपुरुषः भवति चेत् तत्र युष्मच्छब्दार्थः सामान्यतः भवति। युष्मच्छब्दस्य यत् शक्यतावच्छेदकं तदेव सम्बोधनशक्यतावच्छेदकमपि वर्तते, सम्बुद्धिप्रथमा शक्यतावच्छेदकमपि वर्तते इति कृत्वा तत्र तादृशस्थले मध्यमपुरुष आख्यातेन सम्बोध्याया व्यक्तिः, सम्बोध्यायाः तद्व्यक्तेः इत्यस्ति, सम्बोध्या या तद्व्यक्तिः सैव तत्र लक्ष्यते कर्तृत्वेन, नाम सम्बोध्य व्यक्तिरेव कर्तृत्वेन स्वीक्रियते।
आख्यातेन सर्वदा कर्तृत्वं लक्ष्यते इति स्थितिः। सर्वदा नाम कर्तरिप्रयोगे। कर्तृत्वं तत्र स्वीक्रियते। प्रकृतस्थले तत्र स्वीकरणकाले कथं कस्य कर्तृत्वं स्वीक्रियते? सम्बोध्यव्यक्तेः एव कर्तृत्वं स्वीक्रियते। सम्बोध्यकर्तुरेव कर्तृत्वं स्वीक्रियते इत्येवम्। अतः सम्बोध्यायाः तद्व्यक्तेः एव कर्तृत्वेन लक्षणात् न सम्बोध्यातिरिक्तस्य कर्तृत्वप्रसङ्गः इति ध्येयम्। अतः यत्र एवम् उपपादनम् अस्माभिः कर्तुं शक्यते चैत्रपच इत्यादिषु स्थलेषु। अतः कर्तृत्वं क्वचिदपि सम्बोधनप्रथमायाः अर्थः मास्तु इति। अतः द्वितीयादिसाधारण्येन प्रथमासुबर्थस्यापि भावनायां प्रकारत्वमेव सर्वत्र युक्तम् इत्येवं। प्रथमासुबर्थः सम्बोधनरूपार्थः तदर्थस्यापि भावनायां प्रकारत्वेन अन्वयः युज्यते। यद्यपि अत्र तथा निरूपितं चैत्रपच इत्यादिषु स्थलेषु मध्यमपुरुषस्थले आख्यातेन सम्बोध्या या तद्व्यक्तिः अथवा सम्बोध्यतावती या व्यक्तिः तस्याः एव कर्तृत्वेन लक्षण स्वीक्रियते इति कृत्वा कर्तरिलक्षण अस्ति एव। लक्षणापि पुनः कीदृशी स्वीक्रियते? सम्बोध्यव्यक्तेरेव कर्तृत्वमित्येवं लक्षणा स्वीक्रियते। अतः तत्र अनुपपत्तिर्नास्ति, सम्बोध्यस्यैव कर्तृत्वं प्रतीयते इत्येवम् उपपादनं कर्तुं शक्यते चेदपि अन्यस्मिन् स्थले यथा चैत्र गौः आनेय इत्येवं प्रयोगः क्रियते। तत्र पुनः मीमांसकस्य कर्तुर्बोधो न स्यात् ग्रन्थकारोक्तरीत्या। यतोहि तत्र गौः आनेय इत्यादिषु स्थलेषु अथवा गौः आनीय तत्र कर्मणि प्रयोगे तथा वक्तव्यम्। तादृशस्थले पुनः श्रमः भवति। गौः आनेतव्या, पक्तव्यम् इत्येवं रीत्या किञ्चित् यदि उच्यते, अन्नं पक्तव्यम् इत्येवं रीत्या किञ्चित् यदि निरूपणं क्रियते तत्र आख्यातमेव तथा विशेषतः न वर्तते इति कृत्वा, नाम गौः आनेतव्या इत्येवं यदि उच्यते तत्र कर्तरि लक्षणा न भवति, आख्यातेन कर्मणः लक्षणा भवति। नाम कर्मणि प्रयोगः यदि क्रियते, मया कर्मणि कृदन्तप्रयोगः कृतः, तथा कृदन्तप्रयोगम् अकृत्वा कर्मणि प्रयोगे लोट् लकारस्य मध्यमपुरुषस्थले तथा प्रयोगः कर्तव्यः। पच्यस्व इत्येवं किञ्चित् स्यात्। पच्यतां पच्येतां पच्यन्तां पच्यस्व इत्येवम् ओदनः पच्यस्व इत्येवं किञ्चित् स्यात्। तादृशस्थले तत्र किं, यतोहि तत्र कर्तुर्लक्षणा न भवति, पच्यस्व इति न भवति। पच्यस्व इति तत्र सामान्यतः कर्तरि इत्येव भवति। कर्मणि प्रयोगस्तथा कर्तव्यः। रूपं किमिति इदानीं मया ज्ञायते। तथा कर्मणि प्रयोगः तत्र अन्वेषणीयः। तादृशकर्मणि प्रयोगे तत्र उक्तरीत्या पुनः नैयायिकानां श्रमः भवति। कः श्रमः इति चेत् तत्र कर्मणि प्रयोगः वर्तते इति कृत्वा कर्तुर्लक्षणा न भवति, कर्मणः एव तत्र लक्षणा भवति। कर्मणः लक्षणा अस्ति चेत् पुनः सम्बोध्यव्यक्तेः एव कर्तृत्वं लक्षयित्वा यः दोषः इदानीं वारितः अस्ति सः तत्र पुनः वारयितुं अत्र यया रीत्या निरूपणं कृतं सा रीतिः तत्र न भवति इति इत्याद्यापत्तिरस्ति। अतः तत्र पुनः युक्त्यन्तरम् अन्वेषणीयं भवति। युक्त्यन्तरम् इत्यस्य अयमभिप्रायः विधिप्रत्ययः यदा सामान्यतः वर्तते इत्यादि अपि किञ्चित् तत्र वक्तव्यं स्यात्। तदपि सार्वत्रिकं नास्ति। ह्यस्तनपाठे अस्माभिः तथा
चिन्तितमासीत्। पच्यस्व इत्येव भवति कर्मणि प्रयोगे पच्यस्व इत्येव भवति। हे चैत्र ओदनः पच्यस्व इत्येवम्। ओदनः पच्यस्व इत्यस्मिन् स्थले पच्यस्व इत्यत्र आख्यातेन तत्र कर्म लक्ष्यते, कर्तुर्लक्षणा नास्ति, अतः तस्मिन् स्थले कर्तुर्बोधो न स्यात् इत्येवम् आपत्तिरस्ति। चैत्र पच इत्यादौ यद्यपि मध्यमपुरुषस्य आख्यातेन इत्यादि कर्तरिप्रयोगे इयं युक्तिः घटते, कर्मणि प्रयोगे न घटते पच्यस्व इत्यादिषु स्थलेषु। अतः किं वक्तव्यं भवति, विध्यर्थकपदसमभिव्याहारः इति वर्तते, तर्हि तत्र सम्बोधन तत्र किं कर्तरिलक्षण इत्येवं किञ्चित् वक्तव्यं स्यात्। कर्मणि प्रयोगे पुनः विध्यर्थकम् इत्यस्ति, तर्हि तत्र पुनः चैत्र तस्य कर्तृत्वबोधः कथं सम्पादनीयः इति चेत् पुनः तत्र यथा अन्यत्र कर्तरिप्रयोगे कर्तुर्लक्षणा अस्ति, तद्बलादेव कर्तृविशेषः लक्ष्यते इत्यादि युज्यते, कर्मणि प्रयोगे एवं रीतिर्न युज्यते, अतः तत्र युक्त्यन्तरम् अन्वेषणीयम्। तादृशविधिसमभिव्याहारे एतत् एवं किञ्चित् वक्तव्यमेव भवति, तत्र विधिसमभिव्याहारे सति कर्तृत्वं लक्ष्यते इति वा वक्तव्यम्, अथवा युष्मच्छब्दस्यैव कर्तृत्वम् इत्येवं किञ्चित् तत्र उन्नेयं भवति। युष्मच्छब्दस्य कर्तृत्वम् इत्यस्य कः युष्मच्छब्दस्य शक्यतावच्छेदकमेव सम्बोधनप्रथमायाः शक्यतावच्छेदकमस्ति। तर्हि नियमेन मध्यमपुरुषः यदा भवति, मध्यमपुरुषस्थले शमः, मध्यमपुरुषः यदा भवति तत्र युष्मद्युपपदे स्थानिन्यपि मध्यमः इत्युक्तत्वात् युष्मच्छब्दपदप्रयोगाभावेपि मध्यमपुरुषो भवति। नाम तत्र युष्मच्छब्द सामान्यतः अपेक्षते, स्थानिन्यपि मध्यमः इति यथा, नाम तत्र वस्तुतः युष्मच्छब्दार्थः वर्तते, अतः युष्मच्छब्दार्थशक्यतावच्छेदकसमानशक्यतावच्छेदकत्वं यस्मात् सम्बोधनप्रथमायाः अस्ति, तस्मात् तत्र मध्यमपुरुषस्थले यथा युष्मच्छब्दार्थस्य कर्तृत्वं कर्म प्रयोगः कश्चन यः कश्चन भवतु, कर्तरिप्रयोगो वा भवतु, कर्मणि प्रयोगो वा भवतु, युष्मच्छब्दार्थस्य यथा यस्मात् कर्तृत्वं, तस्मात् अत्रापि मध्यमपुरुषस्थले तादृश युष्मच्छब्दार्थ युष्मच्छब्दशक्यतावच्छेदकसमानशक्यतावच्छेदक पदस्य समानशक्यतावच्छेदकत्वात् प्रथमायाः कर्तृत्वबोधः स्वीकर्तुं शक्यते इत्येवं कश्चन नियमः सम्भाव्यते इति सम्भाव्यते। इदानीं पच्यस्व इत्यादिषु वारणं कृतं, यद्यपि चैत्र पच इत्यत्रापि यया रीत्या इदानीं मदुक्तरीत्या वारणं भवति, यतोहि तत्र मध्यमपुरुषः अस्ति, मध्यमपुरुषस्य सद्भावात् युष्मच्छक्यतावच्छेदकसमानशक्यतावच्छेदकत्वं प्रथमायाः वर्तते इति कृत्वा एतादृशरीत्या कर्तृत्वं तत्र वक्तुं शक्यते, कर्मणि प्रयोगेपि वक्तुं शक्यते। कर्तरिप्रयोगे श्रमः एव नास्ति, यतोहि कर्तृत्वं लक्ष्यते, कर्मणि प्रयोगे एवं रीत्या उपपादनं क्रियते चेदपि पुनः चैत्र गौः आनेतव्या इत्येवं यदि प्रयोगः क्रियते, पुनः तत्रापि श्रमः। अतः एतदपि देयं, विधिसमभिव्याहारः अपि देयं। विध्यर्थ प्रत्ययः तत्र पुनः अपेक्षते। विध्यर्थकप्रत्यय स्थले एवं भवति, विध्यर्थकप्रत्ययसमभिव्याहत मध्यम पुरुषः वा भवतु इत्येवं रीत्या इति किञ्चित् वक्तव्यं भवति। परन्तु इदमपि सार्वत्रिकं नास्ति। चैत्र गावानय इत्यादौ घटते, चैत्र ओदनः पच्यस्व इत्यत्रापि घटते, परन्तु एवञ्च चैत्र गौः आनेतव्य इत्यत्रापि घटते, परन्तु चैत्र मैत्रः ग्रामं गच्छेत्
एवं कश्चन विधिः सम्भाव्यते। तादृशविधिस्थले पुनः कर्तृत्वम् अन्यस्यैव मैत्रस्यैव भवति, चैत्रस्य न भवति। अतः विधिप्रत्ययसमभिव्याहारे सम्बोधनस्य इत्यपि सार्वत्रिकं न भवति। अतः अत्र अनुभवः एव शरणमिति वक्तव्यं भवति, अन्य गतिर्नास्ति। सतिसम्भवे तावत्र मध्यमपुरुषस्थले तु एवं नियमः वक्तुं शक्यते। विधिप्रत्ययसमभिव्याहृत मध्यमपुरुषस्थले वक्तुं शक्यते। युष्मशक्यतावच्छेदक समानशक्यतावच्छेदक अस्य कर्तृत्वमित्येवं नियमं प्रकल्प्य वक्तुं शक्यते। गौः आनेतव्या इत्यस्मिन् स्थले चैत्र गौः आनेतव्या इत्यस्मिन् स्थले पुनः श्रमः भवति। अतः तत्र एतदनुरोधेन लक्षण साम्प्रतिकी लक्षण एव तत्र तत्र स्वीकार्य, नाम तथा तात्पर्यान्यथानुपपत्य लक्षण तत्र तत्र ग्राह्य इत्येव वक्तव्यं भवति। यतोहि तत्र विशेषतः इदमित्थम् इति निश्चयः नियमः तथा कल्पयितुं न शक्यते इति भाति इति। अतः द्वितीय आहत्य सामान्यतः काचन व्यवस्था तत्र सम्पादनीया, यत्र एवं व्यवस्था काचन कल्पिता यतैः कर्तृत्वं शक्यार्थः इति मास्तु, नाम सम्बोधनप्रथमायाः अर्थः इति मास्तु, तत् आख्यातेन लक्षयितुं शक्यते कर्तरिप्रयोगे मध्यमपुरुषस्थले इत्येवम् उक्तं। यत्र तु कर्मणि प्रयोगे मध्यमपुरुषः भवति तत्र तु एवं किञ्चित् तत्र लक्षणीयं भवति। युक्तिर्मया तत्र निरूपिता अस्ति। अनन्तरं पुनः कृत्प्रत्ययः यदि भवति, कृत्यप्रत्ययः यदि भवति, चैत्र गौः आनेतव्ये इति, तादृशस्थले पुनः मध्यमपुरुषः नास्ति इत्यादि श्रमः भवति। तत्र यदि एवं किञ्चित् उच्यते विधिप्रत्ययसमभिव्याहारे उच्यते इत्युच्यते चेत् चैत्र मैत्रः ग्रामं गच्छेत् इत्यस्मिन् स्थले पुनः श्रमः। अतः तत्र साम्प्रतिकी नाम तत्र तत्र तात्पर्यान्यथानुपपत्य साम्प्रतिकी लक्षण इत्यङ्गीकरणमेव वरम् इत्येव। बहुषु स्थलेषु सामान्यतः प्रसिद्धेषु स्थलेषु आचार्योक्तिरीत्या तत्र कर्तरिलक्षण अस्ति एव, तत्रैव कर्तृविशेषः लक्ष्यते इत्यादि रीत्या उपपादनं युज्यते इति। अतः द्वितीयादिसाधारण्येन प्रथमसमर्थस्यापि भावनायां प्रकारत्वमेव युक्तम् इति मूलम्। तत्र व्याख्यानम् आख्यातसमानाधिकरणे चैत्रगामानि इत्यादौ कर्तृत्वं विभक्त्यर्थे इति समनन्तरमेव उक्तं मीमांसकमते। तदपि न युज्यते इत्याह वस्तुतस्तु इति। मीमांसकमते यदुक्तं तन्न युज्यते अशक्यत्वादिति, प्रत्ययेन तस्य उपात्तत्वादिति भावः, निवारयितुम् अशक्यत्वात्। तो हि प्रत्ययेन कर्तृत्वं बुध्यते, क्वचित् न बुध्यते इति तु पदस्य स्वभावः नास्ति। पदस्यम् अर्थः इत्युक्तं चेत् सर्वदा उपस्थापयत्येव, बाधे सति त्यज्यते। अतः अत्रापि तद्वारयितुं न शक्यते, प्रत्ययेन तस्य उपात्तत्वादिति। सर्वत्र सम्बोधनमेव सम्बुद्धिप्रथमायाः अर्थः, क्व आख्यातसमानाधिकरणस्थलेपि। सर्वत्र आख्यात असमानाधिकरणस्थले सम्बोधनमेव सम्बुद्धिप्रथमायाः अर्थः इति तु पूर्वं निरूपितम्। इदानीम् आख्यातसमानाधिकरणस्थलेपि सम्बोधनमेव सम्बुद्धिप्रथमायाः अर्थः, न तु कर्तृत्वं। ननु कर्तृत्वस्य सम्बोधनविभक्त्यर्थत्वाभावे चैत्र पच इत्यादौ चैत्राद् अन्यस्यापि पाकादिकर्तृत्वापत्तिः इत्यतः आह चैत्र पच इत्यादाविति। यदि युष्माभिः कर्तृत्वमित्यर्थः न स्वीक्रियते तर्हि चैत्रपच इत्यादौ अन्यस्यापि कर्तृत्वबोधः स्यात्। चैत्रस्यैव यः कर्तृत्वबोधः जायमानः सः न स्यादित्येवम्। तत्र तद्वारणार्थं चैत्रपच इत्यादौ इत्यत्र वारणार्थम् इयं पङ्क्तिरारब्धा इति। लक्षणादिति अस्मन्मते आख्यातस्य कर्तृत्वे लक्षणा स्वीक्रियते, उपपादितं चैतत् सा च सम्बोध्यव्यक्तेरेव कर्तृत्वेन स्वीक्रियते। कर्तरि तु लक्षणा अस्ति, कर्तृत्वेन कर्तरि वा अथवा कर्तृत्वे वा लक्षणा अस्ति, तत्काले सम्बोध्यव्यक्तिसम्बन्धिकर्तृत्वमेव स्वीक्रियते अथवा सम्बोध्यव्यक्तेः कर्तृत्वेन लक्षणा स्वीक्रियते इति। अतः न दोषः इति भावः, प्रकरणार्थमुपसंहरति अत इति। अतः नाम कः प्रथमायाः अपि लिङ्गसङ्ख्यातिरिक्तसम्बोधनरूप अर्थवत्त्वस्वीकारात्। लिङ्गसङ्ख्यातिरिक्तः कश्चन सम्बोधनरूप अर्थः वर्तते, अतः तादृशसम्बोधनरूप अर्थः एव भावनायां प्रकारत्वेन अन्वयति इत्येवम्। अत्र सम्बुद्ध्यर्थनिरूपणं समाप्तं। तदुत्तरकाले पाणिनिमतानुरोधेन प्रथमार्थनिरूपणं वर्तते। तदग्रिमकक्षायां पश्यामः। नमस्कारः।